जय जय श्री सुदर्शना. This is Sri Desika Mangalam, Step 3. श्रीमान वेंकटनाथार्यः कवितार्किककेसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि. श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् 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 विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे. विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे. विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे. सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनां सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनां सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनां वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम्. वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम्. वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम्. नभस्यमाशिश्रोणायाम् अवतीर्णाय सूरये नभस्यमाशिश्रोणायाम् अवतीर्णाय सूरये नभस्यमाशिश्रोणायाम् अवतीर्णाय सूरये विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम्. विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम्. विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम्. पिता यस्यानन्दसूरिः पुण्डरीकाक्ष यज्वनः पिता यस्यानन्दसूरिः पुण्डरीकाक्ष यज्वनः पिता यस्यानन्दसूरिः पुण्डरीकाक्ष यज्वनः पौत्रो यस्तनयस्तोतारम्बायास्तस्य मङ्गलम्. पौत्रो यस्तनयस्तोतारम्बायास्तस्य मङ्गलम्. पौत्रो यस्तनयस्तोतारम्बायास्तस्य मङ्गलम्. वेङ्कटेशावतारोऽयं तद्घण्टां शोथवा भवेत्. वेङ्कटेशावतारोऽयं तद्घण्टां शोथवा भवेत्. वेङ्कटेशावतारोऽयं तद्घण्टां शोथवा भवेत्. यतीन्द्रां शोथवेत्येवं वितर्क्यायास्तु मङ्गलम्. यतीन्द्रां शोथवेत्येवं वितर्क्यायास्तु मङ्गलम्. यतीन्द्रां शोथवेत्येवं वितर्क्यायास्तु मङ्गलम्. श्रीभाष्यकारः पन्थानमात्मना दर्शितं पुनः. श्रीभाष्यकारः पन्थानमात्मना दर्शितं पुनः. श्रीभाष्यकारः पन्थानमात्मना दर्शितं पुनः. उद्धर्तुमागतो नूनम् इत्युक्तायास्तु मङ्गलम्. उद्धर्तुमागतो नूनम् इत्युक्तायास्तु मङ्गलम्. उद्धर्तुमागतो नूनम् इत्युक्तायास्तु मङ्गलम्. यो बाल्ये वरदार्यस्य प्राचार्यस्य परां दयाम्. यो बाल्ये वरदार्यस्य प्राचार्यस्य परां दयाम्.
यो बाल्ये वरदार्यस्य प्राचार्यस्य परां दयाम् अवाप्य वृद्धिं गमितस्तस्मै योग्याय मङ्गलम् अवाप्य वृद्धिं गमितस्तस्मै योग्याय मङ्गलम् अवाप्य वृद्धिं गमितस्तस्मै योग्याय मङ्गलम् रामानुजार्यादात्रेयात् मातुलात् सकलाः कलाः रामानुजार्यादात्रेयात् मातुलात् सकलाः कलाः रामानुजार्यादात्रेयात् मातुलात् सकलाः कलाः अवापविंशद्यब्दे यस्तस्मै प्राज्ञाय मङ्गलम् अवापविंशद्यब्दे यस्तस्मै प्राज्ञाय मङ्गलम् अवापविंशद्यब्दे यस्तस्मै प्राज्ञाय मङ्गलम् श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् सांस्कृतिभिर्द्रामिडीभिर्बह्वीभिर्कृतिभिर्जनान् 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 यः समुज्जीवयामास तस्मै सेव्याय मङ्गलम् यः समुज्जीवयामास तस्मै सेव्याय मङ्गलम् यः समुज्जीवयामास तस्मै सेव्याय मङ्गलम् यख्यातिलाभपूजासु विमुखो वैष्णवे जने यख्यातिलाभपूजासु विमुखो वैष्णवे जने यख्यातिलाभपूजासु विमुखो वैष्णवे जने क्रयणीयदशां प्राप्तस्तस्मै भव्याय मङ्गलम् क्रयणीयदशां प्राप्तस्तस्मै भव्याय मङ्गलम् क्रयणीयदशां प्राप्तस्तस्मै भव्याय मङ्गलम् यस्मादेव मया सर्वं शास्त्रमग्राहिनान्यतः यस्मादेव मया सर्वं शास्त्रमग्राहिनान्यतः यस्मादेव मया सर्वं शास्त्रमग्राहिनान्यतः तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम् तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम् तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् यः कृतं वरदार्येण वेदान्ताचार्यमङ्गलम् यः कृतं वरदार्येण वेदान्ताचार्यमङ्गलम् यः कृतं वरदार्येण वेदान्ताचार्यमङ्गलम् आशास्ते नुदिनं सोऽपि भवेन्मङ्गलभाजनम् आशास्ते नुदिनं सोऽपि भवेन्मङ्गलभाजनम् आशास्ते नुदिनं सोऽपि भवेन्मङ्गलभाजनम् भाद्रपदमासहद विष्णुविमलर्क्षे
वेङ्कटमहीन्द्रपति तीर्थदिनभूते भाद्रपदमासहद विष्णुविमलर्क्षे वेङ्कटमहीन्द्रपति तीर्थदिनभूते भाद्रपदमासहद विष्णुविमलर्क्षे वेङ्कटमहीन्द्रपति तीर्थदिनभूते प्रादुरभवज्जगति रैत्यरिपुघण्टा हन्तकवितार्किकमृगेन्द्रगुरुमूर्त्या प्रादुरभवज्जगति रैत्यरिपुघण्टा हन्तकवितार्किकमृगेन्द्रगुरुमूर्त्या प्रादुरभवज्जगति रैत्यरिपुघण्टा हन्तकवितार्किकमृगेन्द्रगुरुमूर्त्या शशङ्खचक्रलाञ्छनः सदूर्ध्वपुण्ड्रमण्डितः सकण्ठलग्नसत्तुलस्य नर्घपद्ममालिकः शशङ्खचक्रलाञ्छनः सदूर्ध्वपुण्ड्रमण्डितः सकण्ठलग्नसत्तुलस्य नर्घपद्ममालिकः शशङ्खचक्रलाञ्छनः सदूर्ध्वपुण्ड्रमण्डितः सकण्ठलग्नसत्तुलस्य नर्घपद्ममालिकः सितान्तरीयसूत्तरीययज्ञसूत्रशोभितः ममाविरस्तु मानसे गुरुः स वेङ्कटेश्वरः सितान्तरीयसूत्तरीययज्ञसूत्रशोभितः ममाविरस्तु मानसे गुरुः स वेङ्कटेश्वरः सितान्तरीयसूत्तरीययज्ञसूत्रशोभितः ममाविरस्तु मानसे गुरुः स वेङ्कटेश्वरः अनन्तसूरसूनवेऽभिनन्द्यमानवैभवात् दिगन्तवादिहंसजैत्रकालमेघदेशिकात् अनन्तसूरसूनवेऽभिनन्द्यमानवैभवात् दिगन्तवादिहंसजैत्रकालमेघदेशिकात् अनन्तसूरसूनवेऽभिनन्द्यमानवैभवात् दिगन्तवादिहंसजैत्रकालमेघदेशिकात् उपात्त सर्वशासनाय हन्तवर्षविंशतौ पुनः पुनर्नमस्क्रियास्तु वेङ्कटेशसूरये उपात्त सर्वशासनाय हन्तवर्षविंशतौ पुनः पुनर्नमस्क्रियास्तु वेङ्कटेशसूरये उपात्त सर्वशासनाय हन्तवर्षविंशतौ पुनः पुनर्नमस्क्रियास्तु वेङ्कटेशसूरये कवितार्किककलभव्रजकबलीकृतसिंहं कमलापतिकरुणारसपरिवर्धितबोधम् कवितार्किककलभव्रजकबलीकृतसिंहं कमलापतिकरुणारसपरिवर्धितबोधम् कवितार्किककलभव्रजकबलीकृतसिंहं कमलापतिकरुणारसपरिवर्धितबोधम् यतिनायकपदपङ्कजयुगलीपरतन्त्रं भजमानसबुधवेङ्कटपतिदेशिकमनिशम् यतिनायकपदपङ्कजयुगलीपरतन्त्रं भजमानसबुधवेङ्कटपतिदेशिकमनिशम् यतिनायकपदपङ्कजयुगलीपरतन्त्रं भजमानसबुधवेङ्कटपतिदेशिकमनिशम् कलये सततं करुणाजलधिं करुणाविषयं कमलाधिपतेः कलये सततं करुणाजलधिं करुणाविषयं कमलाधिपतेः कलये सततं करुणाजलधिं करुणाविषयं कमलाधिपतेः कलिवैरिषठारिवचोरसिकं कवितार्किककेसरिसूरिगुरुम् कलिवैरिषठारिवचोरसिकं कवितार्किककेसरिसूरिगुरुम् कलिवैरिषठारिवचोरसिकं कवितार्किककेसरिसूरिगुरुम् गुरौवादिहंसां बुधाचार्यशिष्ये जना भक्तिहीना यतीन्द्रा प्रिया स्युः गुरौवादिहंसां बुधाचार्यशिष्ये जना भक्तिहीना यतीन्द्रा प्रिया स्युः गुरौवादिहंसां बुधाचार्यशिष्ये जना भक्तिहीना यतीन्द्रा प्रिया स्युः
यतीन्द्राप्रिया विष्णुकारुण्यदूराः कुतो मुक्तिवार्ता हि तादृग्विधानाम् यतीन्द्राप्रिया विष्णुकारुण्यदूराः कुतो मुक्तिवार्ता हि तादृग्विधानाम् यतीन्द्राप्रिया विष्णुकारुण्यदूराः कुतो मुक्तिवार्ता हि तादृग्विधानाम् वेदे सञ्जातकेदे मुनिजनवचने प्राप्तनित्यावमाने सङ्कीर्णे सर्ववर्णे सति तदनुगुणे निष्प्रमाणे पुराणे वेदे सञ्जातकेदे मुनिजनवचने प्राप्तनित्यावमाने सङ्कीर्णे सर्ववर्णे सति तदनुगुणे निष्प्रमाणे पुराणे वेदे सञ्जातकेदे मुनिजनवचने प्राप्तनित्यावमाने सङ्कीर्णे सर्ववर्णे सति तदनुगुणे निष्प्रमाणे पुराणे मायावादे समोदे कलिकलुषवशाच्छून्यवादे विवादे धर्मत्राणाय यो भूत् स जयति भगवान् विष्णुघण्टावतारः मायावादे समोदे कलिकलुषवशाच्छून्यवादे विवादे धर्मत्राणाय यो भूत् स जयति भगवान् विष्णुघण्टावतारः मायावादे समोदे कलिकलुषवशाच्छून्यवादे विवादे धर्मत्राणाय यो भूत् स जयति भगवान् विष्णुघण्टावतारः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।